अथ सप्तमोऽध्यायः भगवता वुजुः वयं च श्रोतुमिच्छामः पद्मायाश्चरितं शुभं यस्या प्रणयभावेन सुप्रसन्नो हरिस्वयम् श्रीसद्गुरुर्वाच नवं नवं भगवतः पुण्यश्लोकशिखामणेः चरितं द्रष्टुकामोऽसौ उदेति भगवान् रविः सर्वेऽपि गोपवृद्धाश्च हरिकीर्तन तत्पराः स्नात्वा सन्ध्यामुपासीनाः तिष्ठन्ति यमुना तटे इतस्ततः सञ्चरन्त्यो गोप्यश्च परमाद्भुतं गायन्त्यो कृष्णचरितं प्रसूनानि हरन्ति च एवं हि गोपबालाश्च गोवत्सान् लीलया तदा कृष्णातटे चरयन्ति रम्यशाद्वलशीतले चारुसोपानसंयुक्ता महामण्टपसंयुता तमालवृक्षसंवेत तटशोभितगोकुला प्रवालमुक्तिकाकीर्णा हंससारससेविता विकसत्पद्मनिकरा मत्स्यकूर्मसमाश्रिता कालिन्दी शुशुभे तत्र कमनीयगतिर्हरेः संयोगसौख्यलाभेन पवित्रविरजाधिका तदा पद्मानना पद्मा सम्प्राप्य यमुना तटे विविक्तस्थानमागत्य स्नानं चक्रे यथाविधि कुम्भेनादाय सलिलं गच्छन्तीं स्वगृहं प्रति मध्ये मार्गं ददर्शैव भगवान् श्यामसुन्दरः राधया जलसेवार्थं नियुक्ता गोपकन्यका यदृच्छया हरिं वीक्ष्य सम्प्राप प्रेमकौतुकं सुस्निग्धवसनां पद्मां पीनवृत्तपयोधरां कलहंसगतिं चापि चञ्चलापाङ्गवीक्षणां प्रसन्नवदनाम्भोजां पक्वबिम्बफलाधरां श्यामां सौन्दर्यनिलयां विलोक्य चकमे हरिः सापितं वीक्ष गोविन्दं नानाविभ्रमसंयुता गच्छन्ति नापगच्छन्ति पुनः पुनरुदैक्षत तस्या भावोदयं वीक्ष्य कृपया गोपबालकः मन्दं मन्दं चरं तत्र मोहयामास तन्मनः प्रेम्णा निरङ्कुशेनाथ गजेन्द्रगमनो हरिः स्वच्छन्दं पृष्ठतो गत्वा जहारसजलं घटं गृहीत्वा सापि हस्तेन धावन्ति तत्र तत्र न ददौ चतुरा गोपी वञ्चयन्ति हरिं प्रियं बलादाकृष्यतां कृष्णः परिरभ्य पुनः पुनः कुम्भं जग्राह सरसं स्तनकुम्भद्वयं तथा सापि प्रणयकोपेन कुम्भं त्यक्त्वा महापणे स्फोटयन्ति अङ्गुले पङ्क्तिं तस्थौ च स्फुरितादरा सान्त्वयामासतां कृष्णः पद्मां पद्मविलोचनां पुनरादाय यमुना सलिलं स्वयमेव हि ततो जगाम पद्मासा वृषभानोर्गृहं महत् निरङ्कुशं प्रेमभावं स्मरन्ति वनमालिनः पप्रच्छ कारणं देवी विलम्बस्य च राधिका सर्वं तत् वर्णयामास सापि कृष्णस्य चेष्टितं तयोर्विज्ञाय हृदयं दिने तस्मिन् निशान्तरे कुञ्जे संयोजयामास पद्मा पद्मविलोचनौ पद्मामालिङ्ग्य भगवान् प्रसन्नवदनाम्बुजः पप्रच्छ प्रेमभावेन लज्जया वङ्मुखीं तथा श्रीभगवानुवाच प्रातः कलिन्दजातीरे चुम्बनं देहि मे प्रिये इति सम्प्रार्थितापि त्वं मामुपेक्ष्य गृहं गता साम्प्रतं स्वयमेवास्मिन् पुष्पतल्पे लतागृहे च
जवादालिङ्गमां पद्मे चुम्बसि प्रेमपूर्वकम् स्वभावस्त्रीजनस्यायं जानामि वरवर्णिनि कुर्वन्ति प्रणयक्रोधं विनीते प्राणवल्लभे पद्मुवाच अतिक्रमं क्षमस्वेमं प्रातः सूर्यसुतातटे स्वच्छन्दचरितोऽसि त्वम् अहं सच्चरितान्विता विज्ञाप्य वार्षभानव्यै स्वामिन्यै चरितं तव तयानुमोदिताचागं त्वाम् अद्य समुपस्थिता श्रीसद्गुरुरुवाच इत्युक्त्वा लज्जया सद्यः पश्यन्तीं गोपकन्यकां परिरेभे कृपासिन्धुः प्रेमपूर्वं पुनः पुनः प्रातरुत्थाय सानन्दं पद्मया परिरम्भितः जगामनन्दभवनं ववन्दे मातरं तथा श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्द इति श्री श्रीकृष्णप्रेमि महाप्रभु विरचिते श्रीवृन्दावन माहात्म्ये लीलाकाण्डे पद्मापरिणयो नाम सप्तमोऽध्यायः जय बोलो श्री प्रेमिकेन्द्र सद्गुरु महाराज की जय।